श्री नारायण कवचम। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडनेव विनिर्जित्य त्रैलोक्याबुभुजे श्रियम् भगवन्स्तन्ममाख्याहि वर्म नारायणात्मकम् यथा तथाइनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच व्रीतः पुरोहितश्वाश्रो महेन्द्रायानो पृच्छते नारायणाख्यं वरमाह तदिहैकमनाशृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतश्वाङ्गन्करन्यासो मन्त्राभ्यां वागतः शुचिः नारायणमयं वर्म सन्नयोद्भय आगते। पाद्युर्जानुरुदरे हृदशोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवाद्यकरान्तम् अङ्गुल्यङ्गुष्ठपर्वसु नैषेद हृदयोकारं विकारमनुमूर्धनि शकारं तु गुरोर्मध्ये णकारं शिखयादिशेत् वेकारं नेत्युर्जुन्नकारं सर्वसिन्धुषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यानमं सर्वरक्षां नस्ताङ्घ्रिपमहापतकेन्द्रपृष्ठे दरारिचर्मासि गदेषु चाप पाषाण्डधानो अष्टगुणो अष्टबाहो जलेषु मां रक्षतु मदस्य मूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनो व्यात् त्रिविक्रमः खेवतो विश्वरूपः दुर्गेस्त्व्याजी मुखादिषु प्रभु पाय नृसिंहो सूर्यूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनर्जपदंशगर्भाः रक्षत्व सौमाध्वनि यज्ञकल्पः स्वदंशेनुद्धरो वराह रामो द्रिकुटेष्वद्विप्रवासे स लक्ष्मणयाल् भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगथ योगनाथः पायादगुणेशः कपिलकरं बन्धात् सनत्कुमारोऽवतु कामदेवा ददर्शीर्षां मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कुरुमो हरिर्मां निर्यादशेषात् धन्वन्तरी भर्गवान् पार्थपथ्यात् द्वन्द्वाद्भयाद्रिषभो निर्जितात्मा यज्ञश्लोकाद्वताजनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बोधस्तु पाखण्डगणात् प्रमादात् कल्लिकः कलः कलमलात् प्रपातु धर्मावनायुरो कृतावतारः मां केशव गद्यापरातरभ्यात् गोविन्द आसङ्गवमातवेडुः नारायणः प्रहान् उदात्तशक्ति मर्धिन्दे विष्णुरिन्दपाणि देवोपराह्ने मधुग्रधन्वाश्चायं त्रिधामावतु माधवो मां दोषे हृषिकेशौतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामापररात् ईशः प्रत्युष ईशोऽशिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्लतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिरिसैन्यमाशु कक्षं यथा वातसको हुताशः गदेश निस्पर्शन विस्फुलिङ्गे निस्पिण्ढिजितप्रियासि कुसुमाण्डवैनायक्षरक्षो भूतग्रहांश्च चूर्णयारीन तवं यातु धान प्रमथ प्रेतमात्री पिशाच विप्रह घोरदृष्टिन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिग्मधारास्यूरारिसैन्य मीशपर्युक्तमं छिन्धि छिन्धि चक्षुंसि चर्मचन्द्रछादय द्विषां घोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केत्युभ्यो नृभ्य एव च
शरीरशिल्पेभ्यो दंष्टिभ्यो भूतेभ्योऽभ्य एव वा सर्वाण्येतानि भगवन्नामरूपास्तकीर्तनात् प्रयान्तु संक्षयं सत्यो ये नः श्रेयः प्रतीपकाः। गरुणो भगवान् अस्तोत्रस्तो भस्चन्दो मयः प्रभु रक्षत्वशेषकृक्षेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदभ्यो हरेर्नाम रूपयानानुधानिनः बुद्धीन्द्रियः मनः प्राणान् पान्तु पार्षादभूषणा। यथा हि भगवानेव वस्तुतः सदसर्चयत सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः। यथैकात्मानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैश्वरूपेण सदा सर्वत्र सर्वगः। विदिक्षु दिक्षु धर्मवदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहाप्य लोकभयं स्वनेन स्वतेजसा ग्रस्य समस्ततेजाः। मघवन्नितमाख्यातं वर्मनारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन् वृधे। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृश्येत सद्य सारोषात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्राद्विष्किर्हिषेत्। इमां विद्यां पुरा कश्चित् कौशिको धारयन्तिजः योगधारणयाश्वाङ्गं जहोषमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथस्त्रिभिर्तो यत्र द्विजशयः गगनान्यपतत्सद्यः स विमानो हयवाग्शिरा स बालखिलवचनादाय विस्मितः प्रास्य प्राचीर्षसत्यां स्नात्वा धाम सोमनुगात्। श्रीशुक उवाच य इदं शृणुयात् काले योधारेति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाक्षतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृदेशुरान्। श्रीनारायणकवचं सम्पूर्णम्।